अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। इस्रायेल देशस्य प्रधानमन्त्री नेतन्याहु इत्यसौ प्रधानमन्त्रिणा नरेन्द्र मोदिना समं कृतवान् दूरभाषगतं संवादम्। रणनीतिकसहभागितायाः इतोपि संवर्धनार्थम् उपायेषु द्वयोः मध्ये अभवत् चर्चा। नेतृभ्यां तावत् आतङ्कवादं प्रति शून्यसहननीतिः अपि आवर्तिता। संसदः शीतकालिकसत्रस्य अद्य नवमं दिनं राज्यसभायां निर्वाचनपरिष्कारविषयं लोकसभायां विनियोगविधेयकं च अभिलक्ष्य समाचर्येत विचारः। तत्रैव लोकसभायां गतदिने निर्वाचनपरिष्कारविषये चर्चाक्रमे अमितशाहः विपक्षं प्रत्युत्तरितवान्। राहुल गान्धेः अवैधप्रवेशकानां नामानि अपि मतदातृसूच्यां समीहते इत्यपि तेन आक्षिप्तम्। यूनेस्को इत्येतस्य नाम संयुक्तराष्ट्र शैक्षिक वैज्ञानिक सांस्कृतिक संघटनस्य मानवतायाः अमूर्त सांस्कृतिक रिक्तजातस्य प्रतिनिधिसूच्यां समाविष्टम् अभवत् दीपावली पर्व। रक्तदुर्गे समायोजिते यूनेस्को इत्येतस्य विंशे सत्रे जाता सम्बद्धा घोषणा। प्रधानमन्त्री तावत् प्रकाशितवान् मोदम् उक्तवान् च अस्माकं संस्कृत्या मूल्यैः च सम्बद्धमस्ति दीपावली पर्व। सूचना प्रसारण राज्यमंत्री डॉक्टर एल मुरुगन इत्येतदनुसारेण दूरदर्शनाकाशवाणी माध्यमेन आपदा सम्बद्धाः अवधानताः कल्याणकारी योजनाः च देशस्य प्रत्येकमपि जनं प्रति प्राप्तं गताः। अथ भारतेन हॉकी क्रीडायाः कनिष्ठवर्गीयायां विश्वचषक प्रतियोगितायाम् अधिगतं कांस्यपदकम्। अर्जेंटीना दलं द्विगोलाङ्कापेक्षया चतुर्गोलाङ्कसमर्जनपूर्वकं भारतीयदलेन पराजित्य प्रतियोगितायाम् एतस्यां प्रप्रथमं विजितं कांस्यपदकम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी इस्रायेल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहु इत्यसौ च गतदिने दूरभाषगतं संवादं समाचर्य भारते इस्रायेल देशयोः रणनीतिकसहभागितायाः संवर्धनाय उपायेषु चर्चां समाचरितवन्तौ। नेतृद्वयेन आतङ्कवादं प्रति स्वीया शून्यसहनपरा नीतिः पुनरपि ख्यापिता। तावत् प्रधानमन्त्री मोदी न्यायगतानां स्थायिशान्तेः प्रयासान् प्रति भारतपक्षतः समर्थनस्य पुनः पुष्टिं कृतवान्। संवादावधौ उभौ अपि नेतारौ पश्चिमैशिया क्षेत्रस्य स्थितिविषये अपि विचाराणां पारस्परिकम् आदानप्रदानं विहितवन्तौ। संसदः शीतकालिकसत्रस्य नवमे दिने अद्य उच्चसदने निर्वाचनपरिष्कारविषये चर्चा समाचर्येत। तत्रैव राष्ट्रियगीतस्य वन्दे मातरम् इत्येतस्य सार्धैकशतवर्षपूर्तिविषये अपि चर्चा पुनरपि अद्य अग्रे सारिता भवेत्। सममेव राज्यसभायाम् अद्य केन्द्रीयमन्त्री जितेन्द्र सिंहः अन्तरिक्षविभागानाम् अनुदानयाचिकाः आलक्ष्य कार्यान्वयनसम्बद्धं वक्तव्यमपि प्रकाशयेत्। एतेन सममेव स्वास्थ्यपरिवारकल्याणसम्बद्धानि प्रतिवेदनानि अपि उच्चसदने उपस्थापितानि भवेयुः। संसदः शीतकालिकसत्रस्य अद्य नवमं दिनमस्ति। अद्य तावत् राज्यसभायां निर्वाचनपरिष्कारविषयम् अभिलक्ष्य तथा लोकसभायामपि विनियोगविधेयकम् अभिलक्ष्य विचारविशेषः समाचर्येत। ह्यः तावत् लोकसभायां प्रश्नकालः सुचारुतया अनुष्ठितः जातः। एतस्मिन् अवधौ सांसदाः विभिन्नमन्त्रालयान् लक्ष्यीकृत्य जनहितसम्बद्धान् महत्त्वपूर्णप्रश्नान् विहितवन्तः, येषां च उत्तरं सम्बद्धमन्त्रिभिः प्रदत्तम्। लोकसभायां तावत् निर्वाचनप्रक्रियायां परिष्करणविषये अपि चर्चा जाता। गृहमन्त्री अमितशाहः तावत् चर्चायाः एतस्याः समापनम् अकरोत्। वादविवादक्रमे प्रशासनगतपक्षस्य तद्विरहिणः विपक्षस्य च मध्ये विसंवादः अपि भृशं जातः। लोकसभायां निर्वाचन परिष्करण विषये चर्चाक्रमे केन्द्रीय गृहमन्त्री अमितशाहः SIR इत्येतदालक्ष्य अवदत् यत् संसदः 2 दिवसौ यावत् कार्यं तथा न जातम्। विपक्षेण प्रशासनसञ्चालकः पक्षः चर्चां न इच्छति इत्येतस्य सन्देशस्य प्रसारणाय प्रयत्नः कृतः। परं भाजपा इत्येतद्दलम् अथ NDA इत्येतद्दलीयं सङ्घटनं कस्मिंश्चिदपि विषये वादविवादं विधातुं कदापि न पृष्ठे भवति इति सर्वैः अवधेयास्पदम्।
गलत धारणा जनता के बीच में पड़ी कि हम लोग ये चर्चा नहीं चाहते। माननीय अध्यक्ष जी, मैं स्पष्ट करना चाहता हूं, संसद ये देश का चर्चा का सबसे बड़ा पंचायत है और हम भाजपा वाले, एनडीए वाले चर्चा से कभी नहीं भागते। कोई भी मुद्दा हो, संसद के नियमों के अनुसार चर्चा के लिए हम तैयार रहते हैं। लोकसभायां निर्वाचन परिष्कारम् अभिलक्ष्य गृहमन्त्रिणा अमित शाहेन प्रकाशितं भाषणं प्रधानमन्त्री नरेन्द्र मोदी सामाजिके सञ्जालपटले संविभाजितवान् अथ लिखितवान्। गृहमन्त्रिणः अमित शाहस्य उत्तमं भाषणम्। असौ सुदृढतथ्योपस्थापनपुरस्सरम् अस्माकं निर्वाचनप्रक्रियायाः विभिन्नोपक्रमम् अस्माकं लोकतन्त्रस्य शक्तिं च अभिलक्ष्य वक्तव्यं प्रकाशितवान् अथ विपक्षस्य मिथ्यात्वं सर्वसमक्षं समानीतवान् इति। लोकसभायां गतदिने निर्वाचन परिष्कार प्रकरणे चर्चावधौ अकालीदल इत्यस्य सांसदपदासीना हरसिमरत कौर बादलः पञ्जाबराज्यस्य आप इति प्रशासनम् अथ केजरीवालम् आलक्ष्य आक्षिप्तवती। असौ कथितवती यत् मतदानचौर्यगता वार्ता लघ्वी अस्ति। पञ्जाबराज्ये तु प्रशासनमेव चौर्यतां गतमस्ति। हरसिमरत कौर बादलः सारोपम् उक्तवती यत् केजरीवालः पञ्जाब प्रशासनमेव अपहृतवान्, यतः पञ्जाबराज्ये कथञ्चित् प्रतीकात्मकरूपेण एव मुख्यमन्त्री अन्ये मन्त्रिणः च सन्ति इति। लोकसभायां गतदिने प्रश्नकालावधौ रेलमन्त्री अश्विनी वैष्णवः कथितवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे देशस्य रेलस्थात्राणां नवनिर्माणोद्देश्येन सहकृतः आधुनिकीकरणपरः च व्यापकोपक्रमः सञ्चालितं गतः। एतस्यामेव शृङ्खलायां प्रशासनेन अमृतभारत इत्याख्यायाः रेलस्थानकयोजनायाः समारम्भः कृतः अस्ति। अश्विनी वैष्णवः इतोपि उक्तवान् यत् अधिदेशं स्वच्छताविषये विशेषावधानता प्रदीयमाना अस्ति। रेलस्थानकेषु स्वच्छताम् अभिलक्ष्य निरन्तरं प्रयासाः समाचर्यमाणाः सन्ति, येन यात्रिणः सुष्ठु स्वच्छं च वातावरणं प्राप्नुवन्तु। असौ प्रतिपादितवान् यत् उपक्रमाणाम् एतेषां माध्यमेन नवमानकानां स्थापना जाता अस्ति इति। राज्यसभायां प्रश्नकालावधौ शिक्षामन्त्री धर्मेन्द्र प्रधानः प्रतिपादितवान् यत् विद्यालयेषु शिक्षाक्रमे डिजिटल क्लासरूम, स्किल बेस्ड एजुकेशन इत्येताभ्यां यथायुगं समृद्धां स्तरीयां च शिक्षां संवर्धयितुं प्रशासनं भृशं कार्यं करोति इति। मूलतः विद्यालयीया शिक्षा तु राज्यानां विषयः अपि भवति, परं प्रशासनं समग्रशिक्षायोजनायाः अन्तर्गतं केन्द्रेण प्रायोजितायाः योजनायाः माध्यमेन राज्यानां सहायतां करोति इति। सूचना प्रसारण राज्यमंत्री डॉक्टर एल मुरुगन इत्यसौ संसदि प्रश्नं समुत्तरन् संसूचितवान् यत् प्रशासनेन प्रवर्तमानायाः TRP इत्येतस्य नाम दूरदर्शनमानाङ्कनप्रणाल्याः दिशानिर्देशगतेषु नियमेषु इतोपि महत्त्वपूर्णं संशोधनं विहितमस्ति, येन एषा प्रक्रिया भूयोऽपि पारदर्शिनी, विश्वसनीया, प्रतिस्पर्धिनी च स्यात्। सूचना प्रसारण राज्यमंत्री प्रतिपादितवान् यत् प्रशासनेन प्राप्तानां परामर्शानाम् अथ टिप्पणीनां विस्तृत परीक्षणस्य अनन्तरम् ऐषमः नवम्बर मासे उक्त संदर्भे संशोधित नियमः सार्वजनिक परामर्शाय पुनरपि प्रकाशितः अस्ति इति। दिल्ल्याः भारतमण्डपम् इत्यत्र ह्यः मानवाधिकारदिवसस्य अवसरे सम्मेलनविशेषः आयोजितः जातः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या एतस्मिन् सम्मेलने विशदितवती यत् मानवाधिकारायोगेन महिलानां शिक्षार्थं, सुरक्षार्थं च उत्तमं कार्यं विहितमस्ति इति। महिलाओं का सशक्तिकरण और कल्याण मानव अधिकार के प्रमुख आधार स्तंभ है। बेटी बचाओ बेटी पढ़ाओ अभियान के बेटियों की शिक्षा को बढ़ावा मिला है, विशेषकर उन क्षेत्रों में जहां बेटियों की संख्या कम है। मुझे ये देखकर प्रसन्नता होती है कि सरकार की अनेक प्रभावी योजनाओं के माध्यम से महिलाओं की आर्थिक भागीदारी, सम्मान और आत्मनिर्भरता को बल मिला है। मुझे ये जानकर प्रसन्नता है कि आयोग द्वारा सार्वजनिक स्थानों और कर्मस्थलों में महिलाओं की सुरक्षा के विषय पर सम्मेलन का आयोजन किया गया है।
राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या तत्र विशेषतः न्यरूपयत् यत् अस्मदीयदेशेन स्वसीमवर्तिग्रामान् यावत् सम्पर्कः समेधनीयः तत्र निवसद्भ्यः जनेभ्यः अपि मानवाधिकारगतं सर्वं सौविध्यं निःसंशयं सम्प्रापणीयम् इति तया स्वसम्बोधनक्रमे सबलं प्रतिपादितं यत् मानवाधिकारदिशा सर्वतः व्यवहरणं नववर्षस्य एकस्मिन्नेव दिने प्रत्युत प्रतिदिनमेव विधेयम् इति। भारतस्य प्रमुखेषु सांस्कृतिकाध्यात्मिकोत्सवेषु अन्यतमं दीपावलीपर्व ह्यः यूनेस्को इत्येतस्य नाम संयुक्तराष्ट्रशैक्षिकवैज्ञानिकसांस्कृतिकसङ्घटनस्य मानवतायाः अमूर्तसांस्कृतिकरिक्तजातस्य प्रतिनिधिसूच्यां समाविष्टम् अभवत्। एतस्मिन् विषये केन्द्रीयसंस्कृतिपर्यटनमन्त्री गजेन्द्रसिंह शेखावतः सघोषम् अवदत् यत् एतत् एकैकस्यापि भारतीयस्य कृते भावपूर्णं क्षणमस्ति। तदनुसारेण दीपावली न केवलम् आचर्यते प्रत्युत सततम् अनेकवंशक्रमान् यावत् अनुभूयते जीव्यते आत्मसात् च क्रियते। केन्द्रीय संस्कृति पर्यटन मंत्री अवदत् यत् एतत् उद्घोषणं केवलं सम्मानस्वरूपमेव न प्रत्युत दायित्वस्वरूपमपि यत् जीवद्रिक्तभूता संतिष्ठेत दीपावली इति। भारतवासियों के लिए अत्यंत खुशी का विषय कि हमारी इस परंपरा का, हमारे इस त्योहार का, जो त्योहार सर्वस्पर्शी है, सर्वसमावेशी है, सबके जीवन में रोशनी लाने के संकल्प के साथ में मनाया जाता है। वो त्योहार जो असत्य पर सत्य की विजय का प्रतीक है, जो बुराई पर अच्छाई की विजय का प्रतीक है, ऐसे त्योहार को विश्व धरोहर की सूची में मान्यता की दिया जाना निश्चित रूप से हम सब के लिए अत्यंत प्रसन्नता और सौभाग्य का विषय है। मैं इसके लिए माननीय प्रधानमंत्री जी का अभिनंदन और आभार ज्ञापित करते हुए उनको पहली बधाई देना चाहता हूं। प्रकाशोत्सवभूतायाः दीपावल्याः यूनेस्को इत्येतस्य नाम संयुक्तराष्ट्रशैक्षिकवैज्ञानिकसांस्कृतिकसङ्घटनस्य मानवतायाः अमूर्तसांस्कृतिकरिक्तजातस्य प्रतिनिधिसूच्यां समावेशमालक्ष्य प्रधानमन्त्री नरेन्द्र मोदी अपि स्वप्रसन्नतां प्रकटितवान्। सामाजिकान्तर्जालपटले एक्स इत्यत्र प्रधानमन्त्री लिखितवान् देशस्य जगतः च जनेषु भृशम् उत्साहः अस्ति। दीपावली अस्माकं संस्कृत्या तद्गतमूल्यैः च सह सम्बद्धं पर्व। अस्माकं सभ्यतायाः आत्मभूतमेतत् प्रकाशस्य सत्यस्य च प्रतीकभूतमपि। यूनेस्को इत्याख्यस्य सङ्घटनस्य अमूर्तरिक्तसूच्यां दीपावल्याः समावेशनेन पर्वणः एतस्य वैश्विकस्तरे लोकप्रियता प्रवर्धयिष्यति। भगवतः श्रीरामस्य आदर्शभूतानि तथ्यानि अस्माकं सततमार्गदर्शनं कुर्युः नाम इति। भारतेन हॉकी क्रीडायाः कनिष्ठवर्गीयायां विश्वचषकप्रतियोगितायां कांस्यपदकम् अधिगतमस्ति। अर्जेन्टीनादलं द्विगोलाङ्कापेक्षया चतुर्गोलाङ्कसमर्जनपूर्वकं भारतीयदलेन पराजित्य प्रतियोगितायाम् एतस्यां प्रथमं कांस्यपदकं विजितमस्ति इति अवधेयास्पदम्। क्रिकेट क्रीडायाः 20-20 प्रारूपसमन्वितायां पञ्चस्पर्धा संवलितायां शृङ्खलायां भारत दक्षिणाफ्रिकादेशयोः मध्ये अद्य द्वितीया स्पर्धा नवचण्डीगढस्थले जायेत। ध्यातव्यम् अस्ति यत् द्वयोः दलयोः मिथः परः ह्यः क्रीडिता प्रथमा स्पर्धा भारतीयदलेन सप्रभुत्वम् 1,100 धावनाङ्कैः विजिता आसीत्, यत्र विशेषक्रीडकपुरस्कारः हार्दिक पाण्ड्या इत्येतेन लब्धः। तावत् भारतेन प्रथमस्पर्धायाः पश्चात् पुनरपि सम्यक् प्रदर्शनं विधाय पञ्चस्पर्धात्मिकायां शृङ्खलायां द्वितीयामपि स्पर्धां विजेतुं सबलं प्रयत्येत। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।